सहस्रशीरुषा पुरुषः सहस्राक्षः सहस्रपात् सभोविन्विश्वतो भृद्वाः अत्यधिष्ठद्दशाङ्गुलं पुरुष एवेदगुं सर्वं यद्भूतं यस्य भव्यं उताम्रोदत्वशेषाणः यतन्नेनातिरोगति एतावानस्य महिमान् अधोऽध्यायागुच्छपूरुषः पादोष्येह भवात् पुनः ततो विश्वं विचक्रामते शासनानशनेयभि तस्माद्धीरारजायत विराजोऽधिपूरुषः स जातोऽत्यरिक्षतां पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायत्यज्ञमधन्वतां वसन्तोऽस्यासि धाज्यं ग्रीष्मयुग्मशरद्रविः सप्ताश्यासन् परिदयः त्रिशब्दसमिदकृताः एताहमेतं पुरुषं महान्तम् आदित्यवर्णं तमदस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामामि कृत्वा अभिवदं यथास्ते धाता पुरस्ताद्यमुजाजहार चक्रप्रहिद्वान् पुदिशच्चदस्सः तमोवं विद्वानमृतैकभवति नाम्यपन्था विद्यते यनाय यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि पदमाज्ञासन् ते गणागं महिमानः सजन्त्रे यत्र पूर्वे साद्य सन्ति देवाः सहस्रशीरुषं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवं मक्षरं परमं प्रभुं विश्वदपरमान्नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदपुरुष तद्विश्यमुपजीवते पतिं विश्वस्यास्वरगुं शाश्वतगुं शिवमच्युतं नारायणमहाज्ञेयं विश्वाक्ष्मानं परायणं नारायणपरो ज्योति तद्वं नारायणपरः यस्य किञ्चिज्जगः सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्भगेक्षतः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रे अन्तं विश्वशम्भुवं पद्मकोशप्रतिहासकुं रतयम्प्याप्रतोमुखम् अधो निष्ट्याभितस्यान्ते नाभ्यामुपरि तिष्ठति हृदयं दद्विजानीय धिश्वस्यायतनं महत् शान्ततकुस्तिलाभि स्थूलं बध्य कोशसन्निभं तस्यान्ते शुशिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्रे वह्निशिखा अनियोऽध्वयवस्थितः नीलतो यदमुद्यस्व विद्युल्लेखेय भास्वराः
निवारशूकवर्धन्वि पीठाभास्य सत्यरूपमा तस्यासिकाया मध्ये परमात्मा व्यवस्थितः शब्रह्मा शशिवत्सन्दर श्वाक्षर परमस्वराट् ऋतगुं सद्यं ब्रह्मपुरुषं कृष्णपिङ्गलम् उद्धरेदं विरूपाक्षं विश्वरूपाय वै नमः।